त्रिद्वैवं ब्राह्मणो विद्यातस्य देवा असन्वते त्रिशते लक्ष्मी च कन्या बहोरात्रे वासरे नक्षत्राणि रूपमत्रिणो व्याप्तं मा हिरण्यखाणां मुम्बैखाण सर्वलोकं मयिखाण हरिः ॐ महासो दिवानो विभवो नभीमो घनाघनाथो भरचरिकणीनाम कन्दन्दनो निकटे कवीरा ततगोत्रेण अजयता कवीन्द्रः कन्दन्दनेन निमिषेण विष्णुना कृपारेण दुष्यवनेन विष्णुना वरेन्द्रेण जयत सर्वं जुरो नरविभुवस्तेन विष्णुना हरिभुवस्तेने समिखङ्गजपते सगुणविहारयुधीन्द्रो गणेन सगुणविचारितोमपावाहु सर्वगतन्मा प्रतिहिता विरक्ता विरसते परिधीयारते नरक्षोहावित्राम् अववादमानाः प्रभञ्जन्ते प्रवीणो युधाजयन्मेध्यविनारथानां मा बलविज्ञाय स्थविरः प्रवीरः कासान्वादी समानउग्रः अभिवीरो अभिप्रवासहो जयित्रमिन्द्ररथमादिष्टगोपिता गोत्रविदं गोविदं वज्रबाहुं जयन्तमन्मप्रमेणन्तमोजसा इमं सजाता अनुवीराय त्वमिन्द्रकुं सखायो अनुसगुणरवं अधिगोत्राणि सहसा गाहमानो दयो वीरः तदमन्युरिन्द्रः दुष्यवनः प्रतनाकारयोस्माकं तेन अवगुपैतो इन्द्र आदान्तेन बृहस्पतिदक्षिणायज्ञः उदयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो चन्द्रब्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुता कुन्तब्रह्म महामनसां भुवनस्य वानां भोगो देवानां जयतामुदस्तात् उत्तरिकयमगमन्नायुधानि सत्त्वानां मामकानां मनाकुञ्जे उत्तरहन्वादिनां बालिनां निव्रतानां जयतां जन्तुभोगाः अस्माकमिन्द्रः समृते कुर्वते अस्माकं जातिकवस्ता जयन्तो अस्माकं वीरा उत्तरे भवन्तस्मात् उदेवा अवताहवेको अमीकाञ्चितं प्रतिजो वयन्ति गृहाणां गाम्यवे मरेः अभिप्रेः निर्दहरसुत्रोकैरन्तेन निद्रास्तमसा सजन्तं मा अवसृष्टा परापतसर्व्ये ब्रह्मसकुंसिते कर्तामित्रां प्रपद्यस्वमामीकां कञ्चनो शिवा श्रेता जयता नरइन्द्रो वः सर्वयक्षतो ग्राः सन्तु बाहवो न दिव्या यथा सत असौ जासेना मरुतः परेखां भयैतिरः
यमे लोके अलोले अत्यन्तवातो मन्त्रेभ्यो करं नमः प्रमुञ्च धन्वनसमुभयो राज्ञो जाम्मा याचते हस्तैकवा पराता भगवो पपादियन्धनो कवचिनो विशल्यो मारा पुरा महे सन्नस्यजातिका आभुर्जनिधं गति जाते मे दुतमहते बभूवते धनुः तयास्मान् विश्वस्वमयमया परिभुजा परिते धन्वनो हेतिरस्मान् शृणन्तु विश्वतः अतो जयि पुरुषमारे अस्मन्विदेहितम् अवदव्य धनुष्कटुं सहस्राक्षसते पुरे निषिद्ध कल्याणां मुखादितो नमः सुमना भव नमस आयुधाय नाथसाय विष्णवे शुभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महं तमुतमानो अर्भकं मानहुतं तमुतमानहुतितं मानो वधेतितरं ओतमातरं मानः प्रियास्तन्वो रुदरेविधः मानसो वेतनये मानहायुतिमानो गोपुमानो अद्वे पुरी